बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परे ब्रह्मणि कोऽपि न सक्तः परे ब्रह्मणि कोऽपि न सक्तः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। आचार्यशङ्करेण रचितेन मोहमुद्गरम् इति स्तोत्रेण अयं श्लोकः स्वीकृतः। बालः क्रीडायाम् आसक्तः, तरुणः तरुणीसक्तः, वृद्धस्तु सर्वदा चिन्तासक्तः, किन्तु परब्रह्मणि कोऽपि न सक्तः इति। बाल्यावस्था क्रीडायां, युवावस्था युवत्या सह, अशक्तस्य वृद्धस्य वृद्धावस्था तु चिन्तया। आसक्तिः मानवानां सहजस्वभावः एव, किन्तु मिथ्या जगद्वस्तुषु आसक्तिः अनुचितमेव, यतः ब्रह्मसत्यं जगन्मिथ्या इति आचार्यस्य वाणी। भगवदासक्तिः सांसारिकादिविषये निरासक्तिः कर्तव्यं, गुरुवाक्यं न लङ्घयेत्। अतः हे मूढमते, भज गोविन्दं भज गोविन्दम्।